ॐ श्री परमात्मने नमः। ॐ श्री परमात्मने नमः। अथ पञ्चदशोऽध्यायः। अथ पञ्चदशोऽध्यायः। श्रीभगवानुवाच। श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखम्। ऊर्ध्वमूलमधः शाखम्। अश्वत्थं प्राहुरव्ययम्। अश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि। छन्दांसि यस्य पर्णानि। यस्तं वेद स वेदवित्। यस्तं वेद स वेदवित्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः। अधश्चोर्ध्वं प्रसृतास्तस्य शाखाः। गुणप्रवृद्धा विषयप्रवालाः। गुणप्रवृद्धा विषयप्रवालाः। अधश्च मूलान्यनुसन्ततानि। अधश्च मूलान्यनुसन्ततानि। कर्मानुबन्धीनि मनुष्यलोके। कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्येह तथोपलभ्यते। न रूपमस्येह तथोपलभ्यते। नान्तो न चादिर्न च सम्प्रतिष्ठा। नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम्। अश्वत्थमेनं सुविरूढमूलम्। असङ्गशस्त्रेण दृढेन छित्त्वा। असङ्गशस्त्रेण दृढेन छित्त्वा। ततः पदं तत्परिमार्गितव्यम्। ततः पदं तत्परिमार्गितव्यम्। यस्मिन् गता न निवर्तन्ति भूयः। यस्मिन् गता न निवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्ये। तमेव चाद्यं पुरुषं प्रपद्ये। यतः प्रवृत्तिः प्रसृता पुराणी। यतः प्रवृत्तिः प्रसृता पुराणी। निर्माणमोहाजितसङ्गदोषाः। निर्माणमोहाजितसङ्गदोषाः। अध्यात्मनित्या विनिवृत्तकामाः। अध्यात्मनित्या विनिवृत्तकामाः। द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः। द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः। गच्छन्त्यमूढाः पदमव्ययं तत्। गच्छन्त्यमूढाः पदमव्ययं तत्। न तद्भासयते सूर्यः। न तद्भासयते सूर्यः। न शशाङ्को न पावकः। न शशाङ्को न पावकः। यद्गत्वा न निवर्तन्ते। यद्गत्वा न निवर्तन्ते। तद्धाम परमं मम। तद्धाम परमं मम। ममैवांशो जीवलोके। ममैवांशो जीवलोके। जीवभूतः सनातनः।